चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मा भव अम्मा भव जातवेदो लक्ष्मीमनवगामिनी यस्यं हिरण्यं विन्देयं गावस्वं पुरुषानः अश्ववर्मामृतमद्याम् अस्ते नादप्रमोदिने श्रियं देवीमुपाहुरे श्रीमादेवी सदा कांसोस्थितां हिरण्यप्रकारभद्रां वलन्तीं पुष्पं दर्पयन्ते पद्मे स्थितां पद्मवर्णां त्वां भूपवैश्रियां चन्द्रां प्रवासां च सदा चलन्ते श्रियं लोकदेवदुष्टां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीनष्टदं तं वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव भुक्त्योदबिल्वा तस्य फलानि तपसानन्दो यावन्तराजश्च या अलक्ष्मी उपेतु मां देवसख कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमूर्तिं ददातु मे। कीर्तिपाशामलं ज्येष्ठाम् अलक्ष्मीं नाशयम्यहम् अहो देव समुद्यं च सर्पानिर्णोद मे गृहान् गन्धद्वारां दुरादर्शां नित्यपुष्टां करेशिनीम् ईश्वरीं सर्वभूतानां त्वामिहोपवे स्त्रियां मनसा काममाकोटिं वाचो सत्यमधीमहि पशूनां रूपबन्धस्य मयि श्री सहितं यश कर्तमेन पया भूता मयि सम्भवकर्तव श्रेयं वासय मे कुले मातरं पद्ममालिने आपसुजन्तु सिद्धानि चित्तेरैर्विश्वरा आपसुजन्तु सिद्धानि चित्तेरावसमे गृहे नीतदेवीं मातरं श्रेयं वासय मे कुले। अद्रां पुष्करिणीं पुष्यं पिङ्गलं पद्ममालिनी चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मा भव। अद्रां सहकरिणीं जष्टिं सुवर्णां देवमालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मा भव। अम्मा भव जातवेदो लक्ष्मीमनवगामिनी यस्यं हिरण्यं प्रभूतं तावदस्य स्वाविन्देयं पुरुषाणः यसुजे प्रयतो भूत्वा जुभुजा सत्यमन्मः सुक्तं पञ्चसप्तं जसिकामसदनं जपेत्। पद्मानने पद्मवे पद्मपत्रे पद्मनस्ये पद्मदलायताक्षे विश्वस्ये विश्वमनोनुकूले तत्पारपद्मं मयि संनिधत्स्व। पद्मानने पद्मभूयो पद्माख्ये पद्मसम्भवे तन्मे वैद्य पद्माख्ये येन सौख्यं लवाम्यहम्। अस्मदाये गुदाये गुणधनदाये महाधने धनं मे दूषणं देवे सर्वकामांश्च देहि मे। पुत्र पुत्र धनं धान्यं हस्तस्वास्वदे प्रयाणं भवति वादा आयुष्मन्दं करोतु मे। धनमग्रे धनं।